नमो नमः। अद्य अहम् एकां कथां श्रावयामि। पिपासितः काकः। ग्रीष्मकालः आसीत्। एकः काकः पिपासितः आसीत्। सः जलं पातुम् इतस्ततः भ्रमणम् अकरोत्, परं कुत्रापि जलं न प्राप्नोत्। अन्ते सः एकं घटं दृष्टवान्, परन्तु घटे स्वल्पमेव जलम् आसीत्, अतः सः जलं पातुम् असमर्थः आसीत्। सः एकम् उपायं चिन्तितवान्। सः पाषाणखण्डानि घटे अक्षिपत्, पाषाणखण्डानि घटे अक्षिपत्। यावत्पर्यन्तं जलम् उपरि न आगच्छत्, तावत्पर्यन्तं सः पाषाणखण्डानि घटे अक्षिपत्। एतेन क्रमेण घटे जलम् उपरि आगच्छत्। काकः जलं पीत्वा सन्तुष्टः अभवत्। परिश्रमेण एव कार्याणि सिद्ध्यन्ति, न तु मनोरथेन। धन्यवादाः।